सवाभ्यः ओम नमो असवाभ्यः सभापतिभ्यश्च नमो नमः स्वेभ्यो सभापतिभ्यश्च नमो नमः आव्याधीनेभ्यो विजयन्तीभ्यश्च नमो नमः नमः उग्राभ्य स्त्रीगुंहतीभ्यश्च नमो नमो गणेभ्यो गणपतिभ्यश्च नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च नमो नमो ओम गृसेभ्यो गृत्सपतिभ्यश्च नमो नमः वीरूपेभ्यो विश्वरूपेभ्यश्च नमो नमो नमः सेनाभ्यः सेनानिभ्यश्च नमो नमः अर्थेभ्यश्च नमो नमः क्षत्रिभ्यः संग्रहीतृभ्यश्च नमो महदेभ्यो अर्वकेभ्यश्च नमो नमः ओम नमस्तक्षेभ्यो रथकारेभ्यश्च नमो नमः कूलालेभ्यः कर्मारेभ्यश्च नमो नमः निखारेभ्यः वजिष्ठेभ्यश्च नमो नमः स्वादिभ्यो मृगयुभ्यश्च नमो नमः स्वभ्यः स्वपतिभ्यश्च नमो भवाय च दुर्गाय च नमः सर्पाय च पशुपतये च नमो। देख बांध मुक गए जल्दी से छानी। ओम नीलग्रीवाय सुदघंटाय च नमः कवर्धने च ऋत्केशाय च नमः सहस्राक्ष ओम सहस्राक्षाय च सर्वधनुने च नमो गिरिशयाय च श्रीविष्टाय च नमो मेढुष्टमाय च खूमते च नमो रसवाय च ओम नमो रसवाय च वामनाय च व्रते च वरदियसे च नमो वृद्धाय च सवृद्धे हां नहीं हो जाएगी। ओम हरे नमो गिराय च प्रथमाय च नमः आसवे ओम नमः आसवे च आदिराय च नमः शीघ्राय च दिव्याय च नमः पूर्व्याय च प्रसन्नाय च नमः नादेयाय च दिव्याय च ओम नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च अपरजाय च नमो मध्यमाय च प्रगल्भाय च नमः जगन्याय च प्रधन्याय च नमः सौभ्याय च ओम नमः सौभाय च प्रसर्जाय च नमः जम्याय च सम्याय च नमः सौख्याय च असोक्याय च प्रसन्नाय च नमो अर्वज्याय च खल्याय च नमो वन्याय च दुक्षाय च नमो सर्वाय च प्रसर्वाय च नमो आसुखेडाय च सुरथाय च नमो सूराय च वभेदिने च नमो बिल्मिने च कवचिने च नमो वर्वणे वरुधने च नमो सुरुत्ताय च सुरथेनाय च नमः दनुभ्याय च हनन्याय च ओम च हन्याय च धृगणवे ओम नमो धृगणवे च प्रमिसाय च नमो निपंगणे च खु धीमते मते त च नमस्तिक्षणे खवे चायुधी च नमः ओम स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पत्याय च नमः काट्याय च नित्याय च नमः कुल्याय च सरस्याय च नमः नादियाय च वसन्ताय च नमः ओम कुपाय च नमः कुप्पाय च वाट्याय च नमः विद्युत्याय चातप्याय च नमः विद्याय च विद्युत्याय च विद्याय च नमः वर्ज्याय च नमो वात्याय ओम नमो वात्याय च रश्म्याय च नमः वास्तव्याय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः संगवे च वसुमतये च नमः उग्राय च भीमाय च नमः ग्रेवधाय च दुरेवधाय च नमो हन्त्रे च हन्यसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः संभवाय च मयभवाय च नमः संगराय च महेश्वराय च नमः शिवाय च शिवतराय च ओम नमः वर्जाय च नमः प्रतरणाय च उत्तरणाय च नमः नमस्तुत्याय च कुल्याय च नमः सस्याय च भ्यन्याय च नमः सिगत्याय च प्रवाहज्याय च नमः कीगुंशिलाय च क्षराय च नमः प्रवर्धने च पुलस्ताय च नमः नीरिण्याय च प्रपथ्याय च नमो वृज्याय च नमो वृज्याय च गोष्ठ्याय च नमस्तल्पाय च घज्याय च नमो हृदज्याय च निवस्याय च नमः काट्याय च गौरेष्ट्याय च नमः शुष्काय च ओम नमः शुष्काय च हृदयाय च नमः पागुंसभ्याय च रस्याय च नमः लोप्याय च चोप्याय च नमः वज्याय च नमः प्रणाय च दो